करुणातरंग रमणीय जटाकलापं गौरी निरंतर विभूषित वामभागं नारायण प्रिय मदंग मदापहारं वाराणसी पुरपतिं भज विश्वनाथम्। यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहम्। परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थापनार्थाय संभवामि युगे युगे संभवामि युगे युगे। क्रोधात् भवति सम्मोहः सम्मोहः स्मृतिविभ्रमः स्मृतिभ्रंशात् बुद्धिनाशात् बुद्धिनाशात् प्रणश्यति बुद्धिनाशात् प्रणश्यति। कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भूर् मा ते संगोष्ठि कर्मणि। कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भूर् मा ते संगोष्ठि कर्मणि। Do your work sincerely without expecting any result from that karma. Therefore, karma is supreme, karma is powerful. Onde Krishnam Jagadguru, Sarvam Krishnarpanastu. Wish you all the best, sir. And you have to come in the elections, and you have to come with great victory. Thank you so much. Thank you so much. So, photos, please.